पृथिव्यां पयोषधीषु पयोदिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् समर्पयामि पयस्नानान्ते शुद्धोदकस्नानं पयः पृथिव्यां पयोषधीषु पयोदिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् पयस्नानं समर्पयामि पयस्नानान्ते शुद्धोदकस्नानं पयः पृथिव्यां पयोषधीषु पयोदिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् पयस्नानं समर्पयामि पयस्नानान्ते शुद्धोदकस्नानं पयः पृथिव्यां पयोषधीषु पयोदिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् पयस्नानं समर्पयामि पयस्नानान्ते शुद्धोदकस्नानं